సోమవారం రోజున పరమేశ్వరుడికి రుద్రుడికి ఇష్టమైనటువంటి ప్రీతికరమైనటువంటి రుద్ర సూక్తము నమకము పారాయణ. ఓం నమస్తే రుద్రమన్యవ ఉతోత ఇషావే నమః బాహుభ్యాముదతే నమః యాతే రుద్రశివాదనోరఘోరాపాపగాసిని తయా నస్తన్వాసంతామయా గిరిచందాభిజాగసీః యామిషుం గిరిజంతహస్తే బిభర్ష్యస్తావే శివాంగీరత్రతాంకూర్మాహిగ్మోషే పురోషం జగాతు శివేన వజసా త్వా గిరిజాచ్చ వదామసి యథా నస్సర్వమిజ్జగాదయక్ష్మగ్నో సమనా అసాతు అద్యావో జతి వక్త ప్రాథమో దైవ్యోభిషగో అహే గుశ్చ సర్వాంజంభయన్ సర్వాశ్చ యాతు ధాన్యోదరాజీ పరాసువా అసౌ యస్తామ్రో ఆరుణ ఉత బభ్రుస్సు మంగళాః ఏ చైనగ్నో రుద్ర అభితో దచ్యుశ్రుతాः సహస్రజో వైశాగ్యం హేళా ఏమహే అసయ్యోపసర్పాతి నీలగ్రీవో విలోహితః ఉతేనం గోపా దురుశ్రన్నదురుశ్రన్నుదహార్యస్య దృష్టో మ్రోళయాతినః నమోస్తు నీలగ్రీవాయ సహస్రాక్షాయ మీలుషే అథో ఏ అస్య సత్వా नो हन्तेभ्यो गर्नमः प्रमुञ्जधन्वानस्त्वमभयोरात्र्योर्जां याश्चादेहस्त इषावः परादा भागवोप विज्यन्धनुकपर्दिनो विसल्यो बाणवाङ् उत अनेसन्नस्य इषाव आभुरस्य निषङ्गतिः परिदे धन्वानो हेतिरस्मान् वृणक्तु विश्वदाः अथो ये जुदस्तवारे अस्मिन् हितं याते हेतुर्मे लुष्टमहस्ते बभूवादे धनुः तयास्मान् विश्वदस्त्वमायक्ष्मया परिभुजा अवतत्यधनुष्वग्नो सहस्राच्छते जुते निशीर्याशिल्यानां मुखा जीवो न स्वमना भव नमस्तायुधायाना ददायुधुष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वाने मानो महान्तामुतमानो अर्भकं मान उच्छन्तमुतमाना उच्छितं मानो बधेः पितरं मोदमातरं मानप्रियास्तन्वो रुद्ररीरिषः मानस्तोकेतना ये मान आयुषमानो घोषमानो अश्वे सुरीरिषः मानो वीरान् रुद्रभामिनो बधिर्हविष्मन्दः सदमित्वा आहवामहे नमो हिरण्यवाहवेशेनान्ये दिशाञ्च पदाये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदाये नमः नमः षट्पिञ्जाराय त्विषीमते पथीनां पदाये नमो नमो हरिकेशायोपवीतने पुष्टानां पदाये नमः नमो बभ्रुषाय व्याधिनेन्नानां पदाये नमो नमो भवस्य हेत्ये जगातां पदाये नमः नमो रुद्राय दत्तायने क्षेत्राणां पदाये नमो नमः स्तोताय दीवना पदाये नमः नमो रोहिताय स्तपदाये वृक्षाणां पदाये नमो नमो भुवन्तये वार्यवस्कृताय औषधीनां पदाये नमः नमो मन्त्रिणे वाणिजाय गच्छाणां पदाये नमो नमः उच्छेर्गोषाय क्रन्दया ते पत्तीनां पदाये नमः नमः कृत्स्नायताय धावाते सत्त्वानां पदाये नमो नमः सहमानाय निर्व्याधिना व्याधिनीनां पदाये नमः नमः कगुभाय निषङ्गिणे स्तेनानां पदाये नमो नमो निचेरवे परिचरायारण्यानां पदाये नमः नमो वञ्चाते परिवञ्चाते स्थायूनां पदाये नमो नमो निषङ्गिना यशोधेमते तस्काराणां पदाये नमः नमः स्त्रुकायिभ्यो जिघाग्मुदभ्यो मुष्णतां पदाये नमो नमो सीमद्भ्यो नक्तञ्जरद्भ्यो विकृन्दानां पदाये नमः नमः उष्णेशने गिरिजराय कुलुञ्जानां पदाये नमो नमः इजुमद्भ्यो धन्वायुभ्यश्च वो नमः नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयुष्यद्भ्योश्चद्भ्यश्च वो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमः नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमः नमः सभाभ्यः सभापादिभ्यश्च वो नमो नमो श्वेभ्यो स्वापतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगानाभ्यस्तृग्गुहतेभ्यश्च वो नमः नमो गणेभ्यो गणपादिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातापतिभ्यश्च वो नमः नमो गृत्सेभ्यो गृत्सापतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथेभ्यो अरथेभ्यश्च वो नमः नमः क्षत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमो महद्भ्यो अर्भगेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो
नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः नमो निषादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः श्वनिभ्यो मृगयुभ्यश्च वो नमः नमस्वभ्यस्वपादिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपताय च नमो नीलग्रीवाय च चितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिविष्टाय च नमो मेह्लुष्टामाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृद्धे च नमोऽग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पकल्भाय च नमो जघन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिचर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च खल्याय च नमो वन्याय च गच्छ्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेनाय च सुराधाय च नमः सूराय च वभेदिने च नमो बिल्मिने च कवचने च नमो वर्मिणे च वरूधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमुषाय च नमो निषङ्गिने च जुधिमते च नमस्तीक्ष्णे च वे च युधिने च नमः स्वायुधाय च स्वधन्वाने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमः ईर्ध्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपताय च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवताराय च नमः पार्याय च वार्याय च नमः प्रतराणाय च उत्तराणाय च नमस्तीर्थ्याय च कूल्याय च नमः षट्भ्याय च भेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किज्ञोजलाय च क्षयनाय च नमः कपर्दिने च पुलस्तिने च नमः हिरण्याय च प्रबध्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेष्याय च नमो हृद्याय च निवेश्याय च नमः काट्याय च वरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पाग्गोजव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखेदते च प्रखेदते च नमः इषुगुरुभ्यो धनुष्कुरुभ्यश्च वो नमः नमो भक्तिर्गेभ्यो देवानाज्ञो हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विच्छिन्नत्केभ्यो नमः आनिर्हतेभ्यः द्रापे अन्धाजस्पदे दरिद्रनीलालोहिता आशां प्रजानामेषां पशूनां माभेर्मोरोङ्मोजानः किञ्चनामामतु इमा रुद्राय तपसे एकवर्धिने क्षयद्वीराय प्रभारामहे मतीः यथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नानातुरं याते रुद्रशिवातुनो शिवा विश्वाः भेजसि शिवार्धस्या भेजजितया नो मृळजीवसे परिणो हेति रुद्रस्या वृच्चात् परिद्वेषस्या दुर्मतिर्महे गातु अवस्थिरा मघवद्भ्यस्तनुष्वमेध्वस्तोकायतनाय मृळय मेल्हुष्टमशिवादमशिवो न सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचारपिनागं बिभ्रदागाहि विकीर्द्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रज्ञो हेतयोऽन्यमस्मन्निवापन्तु ताः सहस्राणि सहस्रजो बाह्वोस्तव हेतयः
तासामीशानो भगवः पराचीनामुखा कृधि असङ्ख्याता सहस्राणि ये रुद्रा अधिभूम्यां तेषाग्नो सहस्रयोजने वधन्वानि तन्मसि अस्मिन्माहत्यर्नवेन्तरिक्षे भवाधि तेषाग्नो सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाश्चितिकण्ठादिवग्नो रुद्रा उपश्रिताः तेषाग्नो सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाश्चितिकण्ठाः सर्वा अधच्छामाचराः तेषाग्नो सहस्रयोजने वधन्वानि तन्मसि ये वृक्षेषु झट्पिञ्जारा नीलग्रीवा विलोहिताः तेषाग्नो सहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विसिकासक्कबद्धिनाः तेषाग्नो सहस्रयोजने वधन्वानि तन्मसि ये पथां पाधिरक्षिणा ऐलभृदा आयुर्युधाः तेषाग्नो सहस्रयोजने वधन्वानि तन्मसि ये ते अर्थानि प्रचरन्ति सृगाहस्तानि जङ्गिनाः तेषाग्नो सहस्रयोजने वधन्वानि तन्मसि य एतावन्तश्च भूयाग्नो यस्य दिशो रुद्राविदस्थिरे तेषाग्नो सहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि येषां वर्षमिषावः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदी चेर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो बन्धु ते यन्विस्मयश्चानो द्वेष्टितमे जाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो येऽन्तरिक्षे येषां वात इषावः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदी चेर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो बन्धु ते यन्विस्मयश्चानो द्वेष्टितमे जाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषावः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदी चेर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो बन्धु ते यन्विस्मयश्चानो द्वेष्टितमे जाञ्जम्भे दद्मः वयेषते रुद्रभागः सहस्वस्राम्बिकयातञ्जोषस्व स्वाहा एषते रुद्रभाग आगुस्ते पशुः अवा रुद्रमाधिमह्यवा देवन्त्र्यम्बकं यथा नो वस्यासस्करत्यथा नश्रेयासस्करत्यथा नो व्यवसाययात् भेषजमासि भेषजङ्गवेश्वाय पुरुषाय भेषजं सुगं मेषाय मेष्यै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धानम् उर्वारुकमेव बन्धानान् मृत्योर्मुच्छेयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पाति वेदानम् उर्वारुकमेव बन्धानादितो मुच्छेयमामुताः एतेन रुद्रावसेना परोमुजावतोतीः अवाततधन्वापिना गावसकृत्तिवासा अहिग्नोसन्नस्य वश्यान्तोतीः। ॐ